श्री सीतारामचंद्राभ्याम नमः। श्रीमद्वाल्मीकीय रामायणं बालकांडं 51 सर्गः। तस्य तद्वचनं श्रुत्वा विश्वामित्रस्य धीमतः हृष्टरोमा महातेजा शतानन्दो महातपाः। गौतमस्य सुतो ज्येष्ठः तपसा द्योतितप्रभः। रामसन्दर्शनादेव परं विस्मयमागतः। एतौ निषण्णौ सम्प्रेक्ष्य शतानन्दो नृपात्मजौ सुखासीनौ मुनिश्रेष्ठं विश्वामित्रमथाब्रवीत्। अपि ते मुनिशार्दूल मम माता यशस्विनी दर्शिता राजपुत्राय तपोदीर्घमुपागता। अपि रामे महातेजा मम माता यशस्विनी वन्यैरूपाहरत्पूजां पूजार्हे सर्वदेहिनाम्। अपि रामाय कथितं यद्वृत्तं तत्पुरातनं मम मातुर्महातेजो देवेन दुरनुष्ठितम्। अपि कौशिक भद्रं ते गुरुणा मम संगता। मम माता मुनिश्रेष्ठ रामसन्दर्शनादितः। अपि मे गुरुणा रामः पूजितः कुशिकात्मज। इहागतो महातेजा पूजां प्राप्य महात्मनः। अपि शान्तेन मनसा गुरुर्मे कुशिकात्मज। इहागतेन रामेण पूजितेनाभिवादितः। तच्छ्रुत्वा वचनं तस्य विश्वामित्रो महामुनिः प्रत्युवाच शतानन्दं वाक्यज्ञो वाक्यकोविदं। नातिक्रान्तं मुनिश्रेष्ठ यत्कर्तव्यं कृतं मया। संगता मुनिना पत्नी भार्गवेणेव रेणुका। तच्छ्रुत्वा वचनं तस्य विश्वामित्रस्य धीमतः शतानन्दो महातेजा रामं वचनम् अब्रवीत्। स्वागतं ते नरश्रेष्ठ दिष्ट्या प्राप्तोऽसि राघव। विश्वामित्रं पुरस्कृत्य महर्षिम् अपराजितम्। अचिन्त्य कर्मा तपसा ब्रह्मर्षिः अमितप्रभः। विश्वामित्रो महातेजा वेद्म्येनं परमां गतिम्। नास्ति धन्यतरो राम त्वत्तोऽन्यो भुवि कश्चन। गोप्ता कुशिकपुत्रस्ते येन तप्तं महत्तपः। श्रूयतां चाभिधास्यामि कौशिकस्य महात्मनः। यथा बलं यथा तत्त्वं तन्मे निगदतः शृणु। राजासीदेशधर्मात्मा दीर्घकालमरिन्दमः। धर्मज्ञः कृतवेद्यश्च प्रजानां च हिते रतः। प्रजापतिसुतस्त्वासीत् कुशो नाम महीपतिः। कुशस्य पुत्रो बलवान्
कुशनाभः सुधार्मिकः कुशनाभः सुतस्त्वासीत् गाधिरित्येव विश्रुतः गाधेः पुत्रो महातेजा विश्वामित्रो महामुनिः विश्वामित्रो महातेजा पालयामास मेदिनीं बहुवर्षसहस्राणि राजा राज्यमकारयत् कदाचित्तु महातेजा योजयित्वा वरूथिनीम् अक्षौहिणी परिवृतः परिचक्राम मेदिनीं नगराणि च राष्ट्राणि सरितश्च महागिरीम् आश्रमान् क्रमशो राजा विचरन्नाजगामः वसिष्ठस्याश्रमपदं नानापुष्पलताद्रुमं नानामृगगणाकीर्णं सिद्धचारणसेवितं देवदानवगन्धर्वैः किन्नरैरूपशोभितं प्रशान्तहरिणाकीर्णं द्विजसङ्घनिषेवितं ब्रह्मर्षिगणसङ्कीर्णं देवर्षिगणसेवितं तपश्चरणसंसिद्धैः अग्निकल्पैर्महात्मभिः सततं सङ्कुलं श्रीमत् ब्रह्मकल्पैर्महात्मभिः अभक्षैर्वायुभक्षैश्च शीर्णपर्णाशनैस्तथा फलमूलाशनैर्दान्तैर्जितदोषैर्जितेन्द्रियैः ऋषिभिर्वालखिल्यैश्च जपहोमपरायणैः अन्यैर्वैखानसैश्चैव समन्तादुपशोभितं वसिष्ठस्याश्रमपदं ब्रह्मलोकमिवापरं ददर्श जयतां श्रेष्ठो विश्वामित्रो महाबलः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 51 सर्गः।